अनेके ग्रंथाः वेदमूलाः न सन्ति। बहून् ग्रंथान् वयं नाम्नापि न जानीमहे। संस्कृतं विज्ञानं च भिन्नम् अस्ति। यदा वयं संस्कृतं पठामः विज्ञानं जानीमः न, अतः भिन्नम् अस्ति तत्। संस्कृत भाषायां विज्ञान ग्रंथाः न सन्ति इति विज्ञानेन विना जगत् अपूर्णम् इति च अनेके विज्ञानिनः अभिप्रयन्ति। अनुसन्धानं कुर्वाणाः केचन विज्ञानिनः भारतीय वाङ्मयात् अनेकान् ग्रन्थान् पर्यशीलयन् संस्कृत शास्त्रज्ञाः आचार्याः विद्वांसः विभिन्नेषु पुस्तकालयेषु स्वाध्यायपरायणाः नवनवान् वेदमूलान् ग्रन्थान् परिशीलयन्तः शोधलेखोद्धरणरूपेण प्रास्तुवन्। तथा ग्रन्थाः बहवः सन्ति। तानपि वयं कदापि न दृष्टवन्तः अनेके। भारतीय वाङ्मयं संस्कृतगिरा संस्कृतमृतमिति वयं सम्यक् विजानीमहे। वेदकालात् एव अस्माकं देशे विभिन्न शास्त्राणाम् अध्ययनं प्रावर्तत। अनेके विज्ञान ग्रन्थाः वेदमूलाः बहुभिः ऋषिभिः मुनिभिः आचार्यैः शास्त्रज्ञैः विरच्यन्ते। ते ग्रन्थाः सर्वत्र न उपलभ्यन्ते। एतदपि वयं सम्यक् जानीमः। अनेकेषु स्थानेषु एते ग्रन्थाः नोपलभ्यन्ते। केषुचित् पुस्तकालयेषु इमे ग्रन्थाः उपलभ्यन्ते। केचन प्रसिद्धेषु ग्रन्थालयेषु पाण्डुलिपि ग्रन्थरूपेण सन्ति इति अनुसन्धातारः लोकान् सूचयन्ति। इदानीं संस्कृतम् अधीयानाः, इदानीम् अत्र उपस्थिताः अनेके छात्राः संस्कृतम् अध्याप्यमानाः, संस्कृत अध्ययनगत संस्कृतस्य अनागतविधातारः इत्युक्ते भविष्यवेत्तारः, भविष्यनिर्मातारः अनिवार्यरूपेण सर्वत्र न सुलभानां वेदमूलानां विज्ञानग्रन्थानां परिचयं लभेरन् इति एतस्याः संगोष्ठ्याः मुख्यं लक्ष्यम् अस्ति। केषाञ्चन वेदमूलानां विज्ञानग्रन्थानां सामान्यपरिचयम् अत्र अहम् उपस्थापयितुम् इहे। बहवः ग्रन्थाः सन्ति। अहमपि अस्याः संगोष्ठ्याः यदा नाम शीर्षकं निर्धारितं ततः आरभ्य बहु चिन्तनं कुर्वन्नेव एतत् संगृहीतवान्। अनेके ग्रन्थाः सन्ति। तेषां ग्रन्थानां नाम ग्रहणेन परिचयबलेन वयम् एतत् ऊहितुं शक्नुमः अध्ययन अध्यापन परम्परा महती आसीदिति। तत्र प्रथमः ग्रन्थः अस्ति अक्षरलक्षः इति। सर्वशास्त्रसङ्ग्रहोऽयं ग्रन्थः। एन्सैक्लोपीडिक साइंस इति एतस्य आङ्ग्लभाषायां वक्तुं शक्नुमः। अक्षरलक्षः। अस्य ग्रन्थस्य प्रणेता अस्ति वाल्मीकिः। रेखागणितं, बीजगणितं, त्रिकोणमितिः, भौतिकगणितशास्त्र प्रभृतयः 325 गणित प्रक्रियाः, खनिजशास्त्रं, जलयन्त्रशास्त्रं, भूगर्भशास्त्रं, वायुम्, औष्ण्यं, विद्युतं च मापयितुं पद्धतयः इत्यादि अनेके विषयाः अत्र ज्ञाप्यन्ते। तर्हि अत्र ज्ञापितान् विषयान् यदि परिशीलयामः तेन ज्ञायते अध्ययनमपि आसीत्, अध्यापनमपि आसीत्। द्वितीयः ग्रन्थः अस्ति शब्दशास्त्रम्। खाण्डिक ऋषि प्रणीतं सृष्ट्याः चराचर पदार्थानां ध्वनीन् प्रतिध्वनीन् अधिकृत्य शास्त्रमेतत् प्रवर्तते।
कृत्रिमतया ध्वनीनां सर्जनं तेषां स्तर वेगादीनां मापनं चेति विषयाः 5 अध्यायेषु वर्णिताः सन्ति। तृतीयः ग्रन्थः अस्ति लक्षणशास्त्रम्। शकटायन ऋषि प्रणीतं चैतन्य जड स्पष्टु लिंग निर्धारण शास्त्रमेतत्। चतुर्थः ग्रन्थः अस्ति कन्या लक्षण शास्त्रम्। बभ्रु मुनि प्रणीतं कन्या लक्षणानुसारेण सौशील्यादि विषय निर्धारक विधानानि शास्त्रेऽस्मिन् वर्णितानि। पंचमः ग्रन्थः अस्ति शकुन शास्त्रम्। गर्ग मुनि प्रणीतं पक्षिणां ध्वनिम् आधृत्य मनुष्याणां वाचं आधृत्य शुभाशुभ निर्णय विधानम् अत्र ज्ञापितम्। शिल्पशास्त्रम् कश्यप ऋषि प्रणीतं 22 अध्यायेषु 7,300 प्रकाराणि शिल्पानि अधिकृत्य 1,100 प्रकाराणां विग्रहाणां वर्णनम् अस्ति। मंदिराणां राजभवनानां निर्माण स्वरूपम् अत्र वर्णितमस्ति। शास्त्रमेतत् अधिकृत्य विश्वामित्र मय मारुतिर्भिः मनीषिभिः कथिताः विषयाः अपि अत्र प्रस्तुताः सन्ति। एतादृश ग्रन्थानाम् अवलोकनं यदि कर्तुम् आरभन्ते केचन अनुसन्धातारः तर्हि अस्माकम् इदं शीर्षकं सार्थकं तदा भविष्यति। सप्तमः ग्रन्थः अस्ति सूपशास्त्रम्। सुकेश प्रणीतं पाकशास्त्रम् इत्यपि नामान्तरम् अस्य। 800 विधानि व्यञ्जनानि उपदंशाः मिष्टान्नानि पिष्टेन निर्मितानां पाक प्रवृत्तीनां विभिन्न प्रकारकाणां पाकानां रचना विधानम् अत्र उक्तमस्ति। अष्टमः अस्ति मालिनी शास्त्रम्। ऋष्यशृंग प्रणीतं पुष्पाणां संदर्भे पुष्पमाला संग्रथन विधानं पुष्पगुच्छ निर्माणं पुष्पैः नाना प्रकारक शिरोलंकरणानि गुप्त भाषया इत्युक्ते कूट भाषया पुष्पदलोपरि प्रेम संदेश प्रापणं चेति अनेके विषयाः 16 अध्यायेषु विशदीकृताः सन्ति। नवमः अस्ति कालशास्त्रं। भगवता कार्तिकेय प्रणीतं कालः काल विभजनं शुभ अशुभ कालाः तेषाम् अधिदेवताः इति विषयाः अत्र वर्णिताः सन्ति। सामुद्रिका शास्त्रम्। समुद्रदेवेन कथितमिति सामुद्रिका शास्त्रत्वेन प्रसिद्धम्। आदिशेषे शयानस्य श्रीविष्णोः शरीरस्थाः शुभमुद्राः समुद्रदेवः ज्ञापयामास इति। तदुत्तरकाले नारदेन माण्डव्येन वराहेन कार्तिकेयेन च शास्त्रमेतत् विस्तारितमिति। हस्तरेखा शास्त्रमपि एतत् शास्त्रान्तर्गतम् इति अनेन शास्त्रेण ज्ञायते। धातुशास्त्रम्। एवं यदि वयं कथयितुम् अहं सङ्गृहीतवान् अस्मि 23-25 ग्रन्थाः। एतान् ग्रन्थान् नाममात्रं श्रुत्वापि वयम् अनुमातुं शक्नुमः अस्माकं भारते देशे पूर्वम् अस्माकं पूर्वजैः बहुविधानि शास्त्राणि रचितानि। तेषां शास्त्राणाम् अध्ययनं तैः विहितं, तैः अध्यापनं च विहितमिति ज्ञायते। अस्मिन् दिनत्रये विभिन्नेषु सत्रेषु वयं बहुविधान् एतादृश ग्रन्थ विमर्शनपरान् वयं श्रोतरूपेण प्राप्तुं शक्नुमः। अत्र मुख्य वक्तृरूपेण नीरज शर्मा महोदयः, मुख्य अतिथिरूपेण रमेश भारद्वाज महोदयः। एताभ्याम् अपि इदानीं बहु किञ्चित् वयं श्रोतुं शक्नुमः। अतः कालस्य गतिं चिन्तयन् अहम् एतत् सर्वमपि उपस्थापयितुं न इच्छामि। अतः अहं संक्षिप्तम् एतदुक्त्वा अस्माकं भारतीय ज्ञानप्रणाल्यां
विज्ञानं प्रौद्योगिकम् इति उभयमपि शास्त्रम् आसीत्। प्रौद्योगिक के संदर्भे भी अगस्त्य मुनेः विद्युतः उत्पत्ति विधानम्, अगस्त्य संहिता, शिल्पशास्त्र सारः इति, भवन निर्माण वैशिष्ट्यं कालमूल शास्त्रमिति, नगर निर्माण चातुर्यं शुक्रनीतिः, पुनः विश्वकर्म वास्तुशास्त्रं, कालमूल शास्त्रं, जलस्रोतोभिज्ञान शास्त्रं, जलं कुत्र अस्ति, कस्यां भूमौ जलमस्ति इति ज्ञातुं जलस्रोतोभिज्ञान शास्त्रम् एकमस्ति। बृहत् संहितायां बहु किञ्चित् अत्र वर्णितमस्ति। एवं यदि वयं विज्ञानस्य प्रौद्योगिक्याश्च सन्दर्भे अनुसन्धानं कुर्मः, दृष्टिं सारयामः, स्वाध्यायं कुर्मः, तर्हि वयमपि ज्ञातुं शक्नुमः, तदानीं लोकान् वयं ज्ञापयितुं शक्नुमः। अतः अहम् अधिकम् अनुक्त्वा अत्र उपस्थितान् मुख्य अतिथिवर्यान्, मुख्य वक्तृवर्यांश्च अभिनन्द्य तेषां मुखात् वयम् अधिकाधिकं श्रोतुकामाः इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।